अस्य श्री महालक्ष्मी सहस्रनाम स्तोत्र महामन्त्रस्य श्री महाविष्णुर्भगवान् ऋषिः अनुष्टुप् छन्दः महालक्ष्मीः देवता श्रीं बीजं ह्रीं शक्तिः ह्रैं कीलकं मम सर्वपीठा परिहारार्थं सर्वदुःखदुरितदारिद्र्यविनाशार्थं सर्वाभीष्टसिद्ध्यर्थं च श्री महालक्ष्मी प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम्। पद्मानने पद्मकरे सर्वलोकैकपूजिते सान्निध्यं कुरु मे चित्ते विष्णुवक्षस्थलस्थिते। भगवद्दक्षिणे पार्श्वे श्रियं देवीम् अवस्थिताम् ईश्वरीं सर्वभूतानां जननीं सर्वदेहिनाम् चारुस्मितां चारुदतिं चारुनेत्राननभ्रुवम् शुकपोलां सुकर्णाग्रन्यस्तमौक्तिककुण्डलाम्।